राम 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 सुप्रभातं सर्वेषाम्। अद्य वयं ब्राह्मणः सर्पश्च इति नवमं पाठं पश्यामः। आदौ मङ्गलं कुर्मः। गुरुरेव गतिर्गुरुमेव भजे, गुरुनैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोः, मतिरस्ति गुरौ मम पाहि गुरो। सर्वेषां हार्दं स्वागतम्। एतावत्पर्यन्तं वयं सन्धीन् अपि पठितवन्तः। पुनः लेसन् अष्टमं पाठमपि वयं ज्ञातवन्तः। आदौ कण्ठपाठं कुर्मः। कृपया हस्तं तोलयन्तु। रञ्जिनी भगिनी। नमस्ते भगिनी। नमस्ते। प्रथम वयसि पीतं सम्पूर्णं पङ्क्तिं पाठयामि, अनुवदतु। प्रथम वयसि पीतं तोयमल्पं स्मरन्तः, प्रथम वयसि पीतं तोयमल्पं स्मरन्तः। द्विवारम्। प्रथम वयसि पीतं तोयमल्पं स्मरन्तः। शिरसि निहितभारा नारिकेलानराणाम्, शिरसि निहितभाराः नारिकेलानराणाम्। शिरसि निहितभाराः नारिकेलानराणाम्. So whenever we do yati or split, then we can say shirasi nihita bharaha narikelanaraanam. But when we pronounce together the whole pankti together, then we have to say shirasi nihita bhara narikelanaraanam. ददति जनमनल्पा स्वादमाजीवितान्तम्, ददति जलमनल्पास्वादमाजीवितान्तम्। ददति जलमनल्पास्वादमाजीवितान्तम्। न हि कृतमुपकारं साधवो विस्मरन्ति, न हि कृतमुपकारं साधवो विस्मरन्ति। न हि कृतमुपकारं साधवो विस्मरन्ति। धन्यवादः भगिनी। धन्यवाद। यामिनी भगिनी। राम राम राम। राम राम राम। प्रत्यहं प्रत्यवेक्षेत, प्रत्यहं प्रत्यवेक्षेत, प्रत्यहं प्रत्यवेक्षेत, नरश्चरितमात्मनः, नरश्चरितमात्मनः, नरश्चरितमात्मनः। किन्नु मे पशुभिस्तुल्यं, किन्नु मे पशुभिस्तुल्यं, किन्नु मे पशुभिस्तुल्यं, किन्नु सत्पुरुषैरिति, किन्नु सत्पुरुषैरिति, किन्नु सत्पुरुषैरिति। धन्यवादः। धन्यवादः भगिनी। गोपाल कृष्णन महोदय। राम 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 राम। राम राम राम। निन्दन्तु नीतिनिपुणा यदि वास्तुवन्तु, निन्दन्तु नीतिनिपुणा यदि वास्तुवन्तु, निन्दन्तु नीतिनिपुणा यदि वास्तुवन्तु। लक्ष्मीः समाविशतु गच्छतु वा यथेष्टम्, लक्ष्मी समाविशतु गच्छतु वा यथेष्टम्, लक्ष्मी समाविशतु गच्छतु वा यथेष्टम्। अद्यैव वा मरणमस्तु युगान्तरे वा, अद्यैव मरणमस्तु युगान्तरे वा, अद्यैव मरणमस्तु युगान्तरे वा, अद्यैव वा मरणमस्तु युगान्तरे वा, अद्यैव वा मरणमस्तु युगान्तरे वा,
अद्यैव वा मरणमस्तु युगान्तरे वा न्यायात् पथः प्रविचलन्ति पदन्न धीराः न्यायात् पथः प्रविचलन्ति पदन्न धीराः न्यायात् पथः प्रविचलन्ति पदन्न धीराः धन्यवादः महोदय। अग्रे रविशंकर महोदय। हरि ओम् आचार्य। हरि ओम्। राजाघृणी ब्राह्मणः सर्वभक्षी राजागृणी ब्राह्मणः सर्वभक्षी राजागृणी ब्राह्मणः सर्वभक्षी स्त्री चात्र पादुष्टमतिः सहायः स्त्री चात्रपा दुष्टमतिः सहायः स्त्री चात्रपा दुष्टमतिः सहायः प्रेष्यः प्रतीपोऽधिकृतः प्रमादी प्रेष्यः प्रतीपोऽधिकृतः प्रमादी प्रेष्यः प्रतीपोऽधिकृतः प्रमादी त्याज्या अमीयश्च कृतं न वेत्ति त्याज्य अमीयश्च कृतं न वेति त्याज्य अमीयश्च कृतं न वेति। धन्यवादः महोदय। आदित्यन महोदय। नमस्ते गुरुजी। नमस्ते। विद्यया विमलयाप्यलङ्कृतो विद्यया विमलयाप्यलङ्कृतो विद्यया विमलयाप्यलङ्कृतो दुर्जनः सदसि मास्तु कश्चन दुर्जनः सदसि मास्तु कश्चन दुर्जनः सदसि मास्तु कश्चन साक्षरा हि विपरीतताङ्गताः साक्षरा हि विपरीततां गताः साक्षरा हि विपरीततां गताः केवलं जगति तेऽपि राक्षसाः केवलं जगति ते अपि राक्षसाः केवलं जगति तेऽपि राक्षसाः। धन्योऽस्मि। धन्यवादः महोदय। सुधा भगिनी। नमस्ते। नमस्ते। पौलस्त्यः कथमन्यदारहरणे पौलस्त्यः कथमन्यदारहरणे पौलस्त्यः कथमन्यदारहरणे दोषन्न विज्ञातवान् दोषन्न विज्ञातवान् दोषन्न विज्ञातवान् रामेणापि कथन्न रामेणापि कथन्न रामेणापि कथन्न हेमहरिणस्यासम्भवो लक्षितः हेमहरिणस्यास हेमहरिणस्यासम्भवो लक्षितः हेमहरिणस्यासम्भवो लक्षितः अक्षयश्चापि युधिष्ठिरेण सहसा अक्षयश्चापि युधिष्ठिरेण सहसा अक्षयश्चापि युधिष्ठिरेण सहसा प्राप्तो ह्यनर्थः कथम् प्राप्तो ह्यनर्थः कथम् प्राप्तो ह्यनर्थः कथम् प्रत्यासन्न विपत्तिमूढमनसाम् प्रत्यासन्न विपत्तिमूढमनसाम् प्रत्यासन्न विपत्तिमूढमनसाम् प्रायो मतिः क्षीयते प्रायो मतिः क्षीयते प्रायो मतिः क्षीयते। Now I will say it together, Bhagini. You can continue that.
पौलस्त्यः कथमन्यदारहरणे दोषन्न विज्ञातवान् पौलस्त्यः कथमन्यदारहरणे दोषन्न विज्ञातवान् रामेणापि कथन्न हेमहरिणस्यासम्भवो लक्षितः रामेणापि कथन्न हेमहरिणस्यासम्भवो लक्षितः अक्षैश्चापि युधिष्ठिरेण सहसा प्राप्तो ह्यनर्थः कथम् अक्षैश्चापि युधिष्ठिरेण सहसा प्राप्तो ह्यनर्थः कथम् प्रत्यासन्न विपत्तिमूढमनसां प्रायो मतिः क्षीयते प्रत्यासन्न विपत्तिमूढमनसां प्रायो मतिः क्षीयते। धन्यवादः भगिनी। धन्यवादः। अग्रे शंकर महोदय। राम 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 महोदय। राम राम राम। रविनिशाकरयोर्ग्रहपीडनम् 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 गजभुजङ्गविहङ्गमबन्धनम् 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 मतिमताञ्च विलोक्य दरिद्रताम् मतिमताञ्च विलोक्य दरिद्रताम् मतिमताञ्च विलोक्य दरिद्रताम् विधिरहो बलवानिति मे मतिः विधिरहो बलवान् इति मे मतिः विधिरहो बलवान् इति मे मतिः। धन्यवादः महोदय। धन्यवादः। PS कृष्णन् महोदय। राम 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 गुरुजी। राम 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 राम। श्रूयते वा? आं श्रूयते। सुखार्थी वा त्यजेत् विद्याम् सुखार्थी वा त्यजेत् विद्याम् सुखार्थी वा त्यजेत् विद्याम् विद्यार्थी वा त्यजेत् सुखम् विद्यार्थी वा त्यजेत् सुखम् विद्यार्थी वा त्यजेत् सुखम् सुखार्थिनः कुतो विद्या सुखार्थिनः कुतो विद्या सुखार्थिनः कुतो विद्या कुतो विद्यार्थिनः सुखम् कुतो विद्यार्थिनः सुखम् कुतो विद्यार्थिनः सुखम्। धन्यवादः। धन्यवादः। सरिता भगिनी। नमस्कार भगिनी। नमस्ते। नमस्ते। जयन्ति ते सुकृतिनो जयन्ति ते सुकृतिनो जयन्ति ते सुकृतिनो रससिद्धाः कवीश्वराः रससिद्धाः कवीश्वराः रससिद्धाः कवीश्वराः नास्ति तेषां यशः काये नास्ति तेषां यशः काये नास्ति तेषां यशः काये जरामरणजं भयम् जरामरणजं भयम् जरामरणजं भयम्। धन्यवादः। धन्यवादः। अग्रे पद्मावती भगिनी। यथा नमस्ते। यथा कन्दुकपातेनोत्पतत्यार्यः पतन्नपि यथा पतत्यार्य पतन्नपि। पुनः एकवारं। यथा कन्दुकपातेनोत्पतत्यार्यः पतन्नपि यथा कन्दुकपातेनोत्पतत्यार्यः पतन्नपि तथा त्वनार्यः पतति मृत्पिण्डपतनं यथा तथा त्वनार्यः पतति मृत्पिण्डपतनं यथा तथा त्वनार्यः पतति
पिण्डपतनं यथा। धन्यवादः भगिनी। एतावता वयं किं सुभाषितानाम् अभ्यासं कृतवन्तः, कण्ठपाठाभ्यासः। अग्रिमासु कक्षासु अस्य विवरणम् अपि क्रियते। अग्रे शब्दरूपाणि पश्यामः। अनीश महोदय। भगिनी, मम नाम अनीशा अस्ति। अस्तु अनीशा, शब्दं पाठयामि, अनुवदतु। चकारान्तः पुल्लिङ्गः जलमुच् शब्दः। चकारान्तः पुल्लिङ्गः जलमुच् शब्दः। जलमुचौ जलमुचः। जलमुक् जलमुचौ जलमुचः। हे जलमुचौ हे जलमुचः। हे जलमुक् हे जलमुचौ हे जलमुचः। जलमुचं जलमुचौ जलमुचः। जलमुचं जलमुचौ जलमुचः। जलमुचा जलमुभ्यां जलमुग्भिः। जलमुचा जलमुग्भ्यां जलमुग्भिः। जलमुचे जलमुभ्यां जलमुग्भ्यः। जलमुचे जलमुग्भ्यां जलमुग्भ्यः। जलमुचः जलमुग्भ्यां जलमुग्भ्यः। जलमुचः जलमुग्भ्यां जलमुग्भ्यः। जलमुचः जलमुचोः जलमुचाम्। जलमुचः जलमुचोः जलमुचाम्। जलमुचि जलमुचोः जलमुक्षु। जलमुचि जलमुचोः जलमुक्षु। धन्यवादः। धन्यवादः। अग्रे प्रकाश मोहिनी भगिनी। राम राम। राम राम राम। तकारान्तः पुल्लिङ्गः मरुत्शब्दः। तकारान्तः पुल्लिङ्गः मरुत्शब्दः। मरुतौ मरुतः। मरुतौ मरुतः। हे मरुतौ हे मरुतः। हे मरुतौ हे मरुतः। मरुतं मरुतौ मरुतः। मरुतं मरुतौ मरुतः। मरुता मरुद्भ्यां मरुद्भिः। मरुता मरुद्भ्यां मरुद्भिः। मरुते मरुद्भ्यां मरुद्भ्यः। ते मरुद्भ्यां मरुद्भ्यः। मरुतः मरुद्भ्यां मरुद्भ्यः। मरुतः मरुद्भ्यां मरुद्भ्यः। मरुतः मरुतोः मरुताम्। मरुतः मरुतोः मरुताम्। मरुति मरुतोः मरुत्सु। मरुतोः मरुत्सु। धन्यवाद। धन्यवादः। धन्यवादः। मरुत् नाम वायुः इत्यर्थः। जलमुच् नाम मेघः इति अर्थः। अग्रे पद्मावती भगिनी। राम राम राम। जकारान्तः पुल्लिङ्गः भिषज शब्दः। जकारान्तः पुल्लिङ्गः भिषज शब्दः। भिषजौ भिषजः। भिषजौ भिषजः। हे भिषजौ हे भिषजः। हे भिषजौ हे भिषजः। भिषजं भिषजौ भिषजः। भिषजं भिषजौ भिषजः। भिषजा भिषग्भ्यां भिषग्भिः। भिषजा भिषग्भ्यां भिषग्भ्यः भिषग्भिः। भिषजे भिषग्भ्यां भिषग्भ्यः। भिषजे भिषग्भ्यां भिषग्भ्यः। भिषजः भिषग्भ्यां भिषग्भ्यः। भिषजः भिषग्भ्यां भिषग्भ्यः।
भिषजः भिषजोः भिषजाम् भिषजः भिषजोः भिषजाम् भिषजि भिषजोः भिषक्षु भिषजि भिषजोः भिषक्षु भिषजि भिषजोः भिषक्षु भिषजि भिषजोः भिषक्षु। धन्यवादः भगिनी। धन्यवादः। जयराम महोदय। Yes, ma'am. Ram Ram Mahodaya. राम राम राम। जकारान्त स्त्रीलिङ्गः स्रज शब्दः जकारान्त स्त्रीलिङ्गः स्रज शब्दः स्रक् स्रजौ स्रजः स्रक् स्रजौ स्रजः हे स्रक् हे स्रजौ हे स्रजः हे स्रक् हे स्रजौ हे स्रजः स्रजं स्रजौ स्रजः सजौ सजः स्रजा स्रग्भ्यां स्रग्भिः सजा स्रग्भ्यां स्रग्भिः स्रजे स्रग्भ्यां स्रग्भ्यः सजे स्रग्भ्यां स्रग्भ्यः स्रजः स्रग्भ्यां स्रग्भ्यः स्रजः स्रग्भ्यां स्रग्भ्यः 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 स्रजः स्रजोः स्रजाम् सजः सजोः सजां स्रजि स्रजोः स्रक्षु। स्रजि स्रजोः स्रक्षु। धन्यवादः। भिषक् नाम वैद्यः इति अर्थः, स्रक् नाम माला इति अर्थः। विजय महोदय। नमस्ते भगिनी। नमस्ते। तकारान्तः पुल्लिङ्गः बुद्धिमत् शब्दः तकारान्तः पुल्लिङ्गः बुद्धिमत् शब्दः बुद्धिमान् बुद्धिमन्तौ बुद्धिमन्तः बुद्धिमान् बुद्धिमन्तौ बुद्धिमन्तः हे बुद्धिमन् हे बुद्धिमन्तौ हे बुद्धिमन्तः हे बुद्धिमन् हे बुद्धिमन्तौ हे बुद्धिमन्तः बुद्धिमन्तं बुद्धिमन्तौ बुद्धिमतः बुद्धिमन्तं बुद्धिमन्तौ बुद्धिमतः बुद्धिमता बुद्धिमद्भ्यां बुद्धिमद्भिः बुद्धिमता बुद्धिमद्भ्यां बुद्धिमद्भिः बुद्धिमते बुद्धिमद्भ्यां बुद्धिमद्भ्यः बुद्धिमते बुद्धिमद्भ्यां बुद्धिमद्भ्यः बुद्धिमतः बुद्धिमद्भ्यां बुद्धिमद्भ्यः बुद्धिमतः बुद्धिमद्भ्यां बुद्धिमद्भ्यः बुद्धिमतः बुद्धिमतोः बुद्धिमतां बुद्धिमतः बुद्धिमतोः बुद्धिमतां बुद्धिमति बुद्धिमतोः बुद्धिमत्सु बुद्धिमति बुद्धिमतोः बुद्धिमत्सु। धन्यवादः महोदय। एवं यत्र विशेषणानि भवन्ति तत्र गुणवान् इति अस्ति चेत् गुणवत् शब्दः भवति। रूपाणि एवमेव भवन्ति। गुणवान् गुणवन्तौ मकारस्य स्थाने वकारः। गुणवान् गुणवन्तौ गुणवन्तः गुणवन्तं गुणवन्तौ गुणवतः एवं रूपाणि भवन्ति। स्त्रीलिङ्गे तु भवति शब्दः यथा बुद्धिमती बुद्धिमत्यौ बुद्धिमत्यः इति रूपाणि भवन्ति। धातुरूपाणि ईक्षधातोः रूपाणि पश्यामः। राजगोपालन् महोदय। राम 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 महोदय। महोदय यू आर ऑन म्यूट। ईक्षधातोः लट् लकार आत्मनेपदरूपाणि ईक्ष्धातोः लट् लकार आत्मनेपदरूपाणि ईक्षते ईक्षेते ईक्षन्ते ईक्षते ईक्षेते ईक्षन्ते ईक्षसे ईक्षेथे ईक्षध्वे
ईक्षते ईक्षेते ईक्षन्ते नो मध्यमपुरुष ईक्षसे ईक्षेथे ईक्षध्वे ईक्षसे ईक्षेते ईक्षद्वे ईक्षे ईक्षावहे ईक्षामहे ईक्षे ईक्षावहे ईक्षामहे नेक्स्ट वन आल्सो ईक्षधातोः लृट्लकार आत्मनेपदरूपाणि ईक्ष धातोः लुट्लकार आत्मनेपदरूपाणि ईक्षिष्यते ईक्षिष्येते ईक्षिष्यन्ते ईक्षिष्यते ईक्षिष्येते ईक्षिष्यन्ते ईक्षिष्यसे ईक्षिष्येथे ईक्षिष्यध्वे ईक्षिष्यसे ईशिक्ष्येथे ये शिक्षद्वे ईक्षिष्ये ईक्षिष्यावहे ईक्षिष्यामहे ईक्षिक्ष्ये ईक्षिक्ष्यावहे ईक्षिक्ष्यामहे ईशिक्ष्ये ईशिष्ये ईशिक्ष्ये धन्यवादः ईशिक्ष्यावहे ईशिक्ष्यामहे धन्यवादः महोदय धन्यवादः अग्रे रश्मि भगिनी नमस्ते भगिनी। नमस्ते ईक्षधातोः लोट्लकार आत्मनेपदरूपाणि ईक्षधातोः लोट्लकार आत्मनेपदरूपाणि ईक्षताम् ईक्षेताम् ईक्षन्ताम् ईक्षताम् ईक्षेताम् ईक्षन्ताम् ईक्षस्व ईक्षेथाम् ईक्षध्वम् ईक्षस्व ईक्षेथाम् ईक्षध्वम् ईक्षै ईक्षावहै ईक्षामहै ईक्षै ईक्षावहै ईक्षामहे नेक्स्ट वन आल्सो ईक्षधातोः लङ्लकार आत्मनेपदरूपाणि ईक्षधातोः लङ्लकार आत्मनेपदरूपाणि ऐक्षत ऐक्षेताम् ऐक्षन्त ऐक्षेत ऐक्षेताम् ऐक्षन्त ऐक्षथाः ऐक्षेथाम् ऐक्षध्वम् ऐक्षथः ऐक्षथाः ऐक्षेथाम् ऐक्षध्वम् ऐक्षे ऐक्षावहि ऐक्षामहि ऐक्षे ऐक्षावहि ऐक्षामहि धन्यवादः भगिनी धन्यवादः भगिनी। आदित्यन् महोदय नमस्ते भगिनी। नमस्ते ईक्षधातोः विधिलिङ्लकार आत्मनेपदरूपाणि ईक्ष धातोः विधिलिङ्लकार आत्मनेपदरूपाणि ईक्षेत ईक्षेयाताम् ईक्षेरन् ईक्षेत ईक्षेताम् ईक्षेरन् पुनः ईक्षते ईक्षेते ईक्षेताम् ईक्षेरन् ईक्षेत ईक्षेयाताम् ईक्षेरन् ईक्षते ईक्षेयाताम् ईक्षेरन् ईक्षे अडियन् ईक्षेथाः ईक्षेयाथाम् ईक्षेध्वम् ईक्षेयाताः ईक्षेयाताम् ईक्षेध्वम् ईक्षेताः ईक्षेयाताम् ईक्षेध्वम् ईक्षेय ईक्षेवहि ईक्षेमहि ईक्षेय ईक्षेवहि ईक्षेमहि ईक्षेय ईक्षेवहि ईक्षेमहि धन्यवादः महोदय धन्योऽस्मि। एवं ईक्षधातोः रूपाणि वयं ज्ञातवन्तः अग्रे पाठं पश्यामः नवमः पाठः ब्राह्मणः सर्पश्च इति कथा कीदृशी अस्ति इति पश्यामः अस्ति कस्मिंश्चित् अधिष्ठाने हरिदत्तो नाम ब्राह्मणः कश्चन ब्राह्मणः अस्ति तस्य नाम किम् अस्ति हरिदत्तः इति
कुत्र अस्ति सः? कस्मिंश्चित् अधिष्ठाने, अधिष्ठाने नगरे इति एवम् अर्थः। तस्य च कृषिं कुर्वतोपि समीचीनं फलम् अलभमानस्य कालोऽति वर्तते। सः किं कुर्वन् आसीत्? सः कृषिकार्यं कृत्वा जीवनं करोति स्म। एवं कृषिकार्यं कुर्वतापि किं जातं? समीचीनं फलं न प्राप्तं। फलं किं? यत् कृषिकार्ये अथवा धान्यकणं वा भवतु अथवा यत्किमपि सस्यं भवतु अथवा पुष्पाणां भवतु, यत् सः स्थापयति स्म, कृषिकार्यं यत् करोति स्म, तस्य फलं सः सम्यक् रीत्या न प्राप्नोति स्म। एवमेव फलम् अप्राप्य सः कृषिकार्यमेव कुर्वन् आसीत्। एवं कालः अपि गच्छन् आसीत्। अथ एकस्मिन् दिवसे स ब्राह्मणः चिन्ताग्रस्तः उष्णकालावसाने घर्मार्तः स्वक्षेत्रमध्ये वृक्षच्छायायां प्रसुप्तो अनतिदूरे वल्मीकोपरि प्रसारितबृहत्फटाटोपभीषणं भुजङ्गमं दृष्ट्वा चिन्तयामास। किं जातम्? एवं so Haridatta was a Brahmin. He was doing farming. He was for his Jivanopaya, but he was not getting enough fruit for his work. Phalam, enough fruit for his phalam, fruit for his work. So what happened one day? एकस्मिन् दिने किं जातं? सः चिन्ताग्रस्तः। अनेन किं मया एतावत् कार्यं क्रियते चेदपि मया सम्यक् तस्य फलं, कर्मणः फलं न प्राप्यमानम् अस्ति खलु इति चिन्ताग्रस्तः भवति। He was very worried about and he was tired also. So उष्णकालावसाने घर्मार्तः स्वक्षेत्रे किं कृतवान्? उष्णकालः आसीत्, घर्मः. So because of the heat, he was very tired, and what he did means he किं तत्र एकं वल्मीकं दृष्टवान् स्वक्षेत्रमध्ये वृक्षच्छायायां। तस्य क्षेत्रस्य समीपे एव एकं किम् आसीत्? वल्मीकः आसीत्। तं दृष्ट्वा सः तत्र किं दृष्टवान् इति चेत् तत्र प्रसारित बृहत् फटाटोपभीषणं भुजङ्गमं। भुजङ्गमः नाम सर्पः इति अर्थः। फटः नाम फण अथवा फणः इत्यपि वदन्ति। वल्मीकस्य उपरि कः आसीत्? सर्पः आसीत्। कथम् आसीत् सः सर्पः इति चेत् तस्य फणीं सः प्रसार्य तत्र स्थितः आसीत्। तादृशं सर्पं दृष्ट्वा सः किं चिन्तितवान्? नूनमेष क्षेत्रदेवता मया कदाचिदपि न पूजिता। एषा क्षेत्रदेवता स्यात्, अस्य क्षेत्रस्य देवता इति मत्वा सः किं चिन्तयति? अत्र क्षेत्रदेवता अस्ति इति मया एतावता न ज्ञातम्, अज्ञात्वा मया पूजा अपि न कृता खलु इति सः चिन्तयति। ततः अग्रे किं भवति? तेनेदं मे कृषिकर्म विफलीभवति। अतः सः किं कृषिकर्मणः फलं किमर्थं न प्राप्यमानमस्ति इति सः कथं चिन्तयति? मया क्षेत्रदेवतायाः पूजा न कृता एतावता, अतः यद्यत् कार्यं मया क्रियते तस्य फलं मया न प्राप्यमानम् अस्ति। अतः तत्कर्मणः तत्कर्म कथं जायमानमस्ति? विफली भवति। विफली फलं न प्राप्यते, विफली भवति इति, फ्रूटलेस। सो द फार्मिंग इज बिकमिंग फ्रूटलेस इति सः चिन्तयति। तदस्याः अहं पूजामद्य करिष्यामि। तर्हि
अस्याः क्षेत्रदेवतायाः पूजाम् अहं करिष्यामि। कदा करिष्यामि? अद्यैव पूजां करिष्यामि इति सः चिन्तयति। इत्यवधार्य इति विचिन्त्य कुतोपि क्षीरं याचित्वा कुतश्चित् some place he brought the milk, yachate iti, beg for a milk. शरावे निक्षिप्य, शरावः नाम पात्रविशेषः, मृत्पात्रं वा स्यात्। शरावे निक्षिप्य, शरावे तत् क्षीरं संस्थाप्य वल्मीकान्तिकम् उपगत्य उवाच। वल्मीकं यत्र सर्पः निवसति सः वल्मीकः इति उच्यते। तस्य अन्तिकं समीपं निकटं उपगत्य गत्वा उवाच, उक्तवान्। So what he did, what the Brahmana did means he begged for milk from somewhere and placed it in a cup and approached to the Valmika and he said, Bhoho Kshetrapala, Maya etavantam kalam न ज्ञातं यत् त्वम् अत्र वससि। किं वदति? मया न ज्ञातमासीत्, अद्यैव अहं भवन्तं दृष्टवान्, भवान् अत्रैव वसति, वासं करोति इति अहं न ज्ञातवान् आसम् इति सः वदति। तेन पूजा न कृता। For the same reason I did not do any puja for you. तत् साम्प्रतं क्षमस्व इति। अतः इदानीम् एतावत्पर्यन्तं मया न ज्ञातमासीत्, अतः पूजा न कृता। इदानीं ज्ञातवान्, अतः सम्प्रति इदानीं मां क्षमस्व, प्लीज फॉरगिव माय मिस्टेक इति सः ब्राह्मणः क्षेत्रपालं सर्पं पृच्छति, निवेदयति। एवमुक्त्वा दुग्धञ्च निवेद्य गृहाभिमुखं प्रायात्। एवं किं करोति? एवं मां क्षमस्व इति सर्पं क्षेत्रपालं सम्प्रार्थ्य सः दुग्धं तत्पात्रे, मृत्पात्रे शरावे सः दुग्धं संस्थाप्य गृहाभिमुखं, गृहं प्रति सः गच्छति। प्रआयात्, याति इति लट्लकारे, प्रायात् इति लङ्लकारः। गृहाभिमुखं सः गच्छति। ततः किं भवति? अथ प्रातर्यावत् आगत्य, पुनः प्रातः सः किं करोति? प्रातः आगच्छति। प्रातर्यावदागत्य पश्यति, आगत्य किं करोति? मृत्पात्रं शरावं पश्यति। यावत् दीनारमेकं शरावे दृष्टवान्। तत्र किम् आसीत्? शरावे दीनारं, सुवर्णनाण्यं निष्कम् एकं दीनारं तत्र शरावे सः पश्यति। एवञ्च प्रतिदिनम् एकाकी समागत्य तस्मै क्षीरं ददाति। एवं सः किं करोति? प्रतिदिनं सः क्षीरमानयति। क्षीरमानीय क्षेत्रपालं संस्मृत्य क्षीरं तत्र शरावे स्थापयति। एवं प्रतिदिनं सः क्षीरं सर्पाय क्षीरं ददाति स्म। एकैकञ्च दीनारं गृह्णाति। प्रतिदिनं एकैकं यदा यदा सः स्थापयति, यस्मिन् दिने सः स्थापयति, तस्मिन् दिने सः प्रत्येकस्मिन् दिने एकैकं दीनारं सुवर्णनाण्यं सः प्राप्नोति। अथ एकस्मिन् दिवसे किं भवति? वल्मीके क्षीरनयनाय पुत्रं नियुज्य ब्राह्मणो ग्रामान्तरं जगाम। एकस्मिन् दिने तेन किं ग्रामं प्रति गन्तव्यम् आसीत्। अतः सः किं चिन्तयति? क्षेत्रपालाय क्षीरसमर्पणम् अवश्यं मया करणीयं,
परन्तु अद्य अहं न शक्नोमि, अतः अहं पुत्रं वदामि, तत्र गत्वा क्षीरं स्थापयतु इति पुत्रं सूचयामि इति विचिन्त्य सः पुत्रं तत्कर्मणि पुत्रं सः नियोजयति। नियोज्य सः ग्रामान्तरम् अन्यं ग्रामं प्रति गच्छति। पुत्रोऽपि क्षीरं तत्र नीत्वा संस्थाप्य च पुनर्गृहं समायातः। पुत्रः किं करोति? पित्रा उक्तमस्ति एतत् कार्यं करणीयमिति, अतः अहमपि क्षीरं नीत्वा क्षेत्रपालाय समर्पयामि इति विचिन्त्य पितुः वचनं परिपाल्य क्षीरं नयति, तत्र शरावे क्षीरं संस्थापयति, पुनः गृहं प्रति प्रत्यागच्छति। पुनः अग्रिमे दिने तेन गन्तव्यं खलु। पिता कति दिनानि गतवान् इति न ज्ञायते। दिनान्तरे तत्र गत्वा दीनारमेकं च दृष्ट्वा गृहीत्वा च चिन्तितवान्। इदानीं पुत्रः पुनः अग्रिमे दिने सः तत्र गच्छति, वल्मीकसमीपं गच्छति। तत्र शरावे सः किं पश्यति? दीनारं सुवर्णनाण्यं पश्यति। दृष्ट्वा किं करोति? तद् नाण्यं स्वीकरोति। स्वीकृत्य सः आलोचयति, चिन्तयति। किमिति चिन्तयति? नूनं सौवर्णदीनारपूर्णो वल्मीकः, तदेनं हत्वा सर्वम् एकवारं ग्रहीष्यामि। किं चिन्तयति सः पुत्रः? अयं वल्मीकः यः अस्ति सः सम्पूर्णं दीनारयुक्तः स्यात्। तस्य वल्मीकस्य अन्तः बहूनि सुवर्णनाण्यानि स्युः इति सः विचिन्त्य किं चिन्तयति? एकवारमेव अहं यदि वल्मीकस्य नाशं करोमि तर्हि युगपत् एकवारमेव सर्वाणि सुवर्णनाण्यानि अहं प्राप्तुं शक्नोमि इति विचिन्त्य इत्येवं सम्प्रधार्य अन्येद्युः क्षीरं ददता ब्राह्मणपुत्रेण सर्पो लगुडेन शिरसि ताडितः इति सः अग्रिमे दिने चिन्तयति। यदा सः दीनारं सुवर्णनाण्यं पश्यति तदा वल्मीकम् अहं सर्वं नाशं कृत्वा सुवर्णनाण्यानि प्राप्स्यामि इति चिन्तयति। तथा सः ज्ञात्वा किं करोति? क्षीरं ददता ब्राह्मणपुत्रेण, क्षीरम् एवं यदा क्षीरं तत्र स्थापितवान्, यदा क्षीरस्थापनानन्तरं सर्पः तत्र आगच्छति, तदानीं सर्पः लगुडेन शिरसि ताडितः। लगुडः नाम काष्ठः इति अर्थः, स्टिक्। यदा सर्पः क्षीरं पातुं तत्र वल्मीकात् बहिः आगतः तदा ब्राह्मणपुत्रः किं करोति? दण्डेन अथवा काष्ठेन सर्पस्य शिरसि ताडयति, प्रहारं करोति। ततः कथमपि दैववशात् जीवितः एव सर्पः रोषात् तमेव तीव्रविषदंशनैः तथा अदशत् यथा स सद्यः पञ्चत्वमुपगतः। सर्पस्य गुणः अथवा स्वभावः कः? दंशनस्वभावः। सः तस्यापि भीतिः भवति। यदि वयं तत्र तस्य समीपं गच्छामः, तस्य भीतिः कीदृशी भवति? एते मां मारयेयुः इति भीतिः भवति। परन्तु अत्र सः किं चिन्तितवान्? सर्पः किं चिन्तितवान्? एषः ब्राह्मणपुत्रः मां क्षीरं ददाति, क्षीरं मह्यं ददाति, अतः अयम् उत्तमः स्यात् इति मत्वा सः यथा प्रतिदिनं करोति स्म तथा क्षीरं पातुम् आगतवान्। परन्तु किं जातं? ब्राह्मणपुत्रः किं कृतवान्? काष्ठेन तं ताडितवान्। दैववशात् तस्य
किं जातं ताडनात् परमपि दैववशात् अमुक्तजीवितः एव किं he was saved अथवा किं वक्तुं शक्नुमः यद्यपि ताडनं प्राप्तं तथापि जीवः तस्मिन् सर्पे अस्ति अतः अमुक्तजीवितः एव सर्पः रोषात् क्रोधेन सः किं करोति तीव्रविषदंशनैः दंशनं सर्पस्य स्वभावः किं करोति अनुक्षणं तस्य दन्तैः सः तं दशति यथा सः सद्यः पञ्चत्वम् उपगतः कथं सः कथं सर्पः दष्टवान् इति चेत् तस्य दशनात् अनुक्षणं दशनात् परमेव सः ब्राह्मणपुत्रः पञ्चत्वं प्राणान् त्यक्तवान् पञ्चत्वं किमर्थम् उच्यते इत्युक्ते पञ्चभूतेषु लीनः भवति इत्यस्मिन् अर्थे पञ्चत्वम् उपागतः पञ्चत्वं मरणं प्राप्तवान् इति ततः किं भवति स्वजनैश्च नातिदूरे क्षेत्रस्य काष्ठसञ्चयैः संस्कृतः ततः किं भवति तस्य परिवारजनैः तथा तत्र क्षेत्रसमीपे विद्यमानैः जनैः सः काष्ठसञ्चयैः काष्ठराशिभिः सः संस्कृतः किं मरणात् परं यः संस्कारः क्रियते तेन सह संस्कृतः अथ द्वितीयदिने इदानीं द्वितीयदिने किं भवति तस्य पिता समायातः पिता ग्रामं गतः आसीत् सः पुनः प्रत्यागतः ग्रामं प्रत्यागतः स्वजनेभ्यः सुतविनाशकारणं श्रुत्वा मत्पुत्रेण स्वकर्मणः फलम् अनुभूतम् किं ज्ञातवान् विषयं सः ज्ञातवान् कैः ज्ञातवान् स्वजनेभ्यः तस्य जनेभ्यः ये क्षेत्रसमीपे आसन् तेभ्यः सः सुतस्य मरणं कथं जातं कथं तस्य विनाशः जातः इति सः श्रुतवान् तैः श्रुतवान् अतः सः किं चिन्तयति यत् मम पुत्रेण कीदृशं कर्म कृतं तस्य कर्मणः सः फलम् अनुभूतवान् दुष्टं कर्म कृतवान् अतः तस्यापि विनाशः जातः इति सः चिन्तितवान् सर्पेण युक्तमेव कृतमिति मन्यमानोऽपि यद्यपि सः किं सर्पस्य नाशं कर्तुम् इष्टवान् अतः तस्य नाशः जातः इदं तु सर्पेण यद् दंशनं कृत्वा पुत्रस्य नाशः अथवा पुत्रस्य मरणं प्रापितं तत् युक्तमेव सम्यगेव सर्पेण सम्यक् कार्यं कृतम् इति चिन्तयन्नपि मनसि चिन्तयन्नपि सुतविनाशात् दुःखम् अनुभूतवान् तथापि सुतः पुत्रः मरणं प्राप्तवान् इति दुःखं तु आसीतेव तत् दुःखं सः अनुभूतवान् इति एवम् अत्र ब्राह्मणः सर्पश्च इति कथा अस्ति अतः अस्माभिः किं करणीयं कस्य कृते अपि कष्टम् अथवा क्लेशः न दातव्यः यदि वयं क्लेशं जनयामः क्लेशं कष्टं दद्मः तस्य कर्मणः फलं वयं कालान्तरे वा अथवा कानिचन दिनात् परं वा वयं तस्य कर्मणः फलं वयम् अनुभवामः इति अनेन ज्ञायते अतः सर्वदा किं परोपकारार्थम् इदं शरीरम् इति यथा सुभाषितमस्ति तद्वत् सर्वेषामपि अस्माभिः यथाशक्ति सहायं कुर्मः
तत्रापि सर्पस्य एव अन्याः अपि कथाः सन्ति। सम्प्रति अस्याः कथायाः अनुगुणं किं क्लेशः न दातव्यः इति। प्रातर्यावत् आगत्य सन्धिच्छेदः कः? प्रातः यावत् आगत्य इत्येवं विभागः करणीयः। अत्र प्रसारितबृहत्पटाटोपविभीषणः इत्यत्र इदं समस्तपदमस्ति, समासः वर्तते। पदशः एवं यदि विभागः अपेक्षितः तर्हि प्रसारितबृहत्पटा आटोपभीषणः इति छेदः भवति। अत्र पाठे प्रश्नः अस्ति चेत् you can ask or you can raise your hand. If you have any doubts in this lesson, you can raise your hand. Yes, Rajaraman Mahodaya. Namo Namaha. Namo Namaha. Nati Dure means nearby, is it? Nati small, nearby? Yes, yes, Mahodaya. Nati. धन्यवाद. न अति दूरे समीपे इति तथा विभागः. धन्यवाद धन्यवाद. काष्ठसञ्चयैः, काष्ठराशिभिः, बहवः काष्ठाः, बहुभिः काष्ठैः इति अर्थः. With the huge sticks or wood. अग्रे गोपाल कृष्णन महोदय. Ram Ram. Ram Ram. Can you please tell the English meaning paragraph wise as you told in the beginning? Beginning 1 or 2 paragraphs you told the English meaning. So same way Okay. again for each paragraph we can just repeat. Okay. After reading the sentence, you please tell the English meaning so that we'll be able to catch up. Okay, fine. Dhanyawad. So first paragraph, you got the meaning, I think. So there was a Brahmana named by Haridatta. He was living in some place, certain town. So he was doing Krishi Karya, but whatever he was doing the farming, but he was not getting such fruit for his work. So he was not getting the enough fruit for his work. So someday what happens? He was very worried about his work. Why I am not getting the proper crop? Why it is happening for me like that? He was very about his work, and it was a very summer season. So because of heat, he was tired and he wanted to take some rest. So what he did, he went in his own field. He went under the tree. He slept. So near the tree there was a one Valmika. So there at that time what he sees means he saw one serpent that which was expanded his hood. So he saw that serpent and he thought he thought that I have not I think
this is a Kshetra Devata. This may be the Kshetra Devata. I did not know that the Kshetra Devata resides here. He stays here. I did not know that. So I have not worshipped any time. So he thinks like that. So for the same reason, what I am working or for what I am doing, the current farming, for that reason, I am not getting the proper output or proper fruit. That's why it is my work is becoming fruitless, he thinks. So I worship from today onwards. I worship the Kshetra Devata. He thinks like that. And after thinking like this, what he did means he begged milk from somewhere and he placed it in a cup and he went to near the Valmika. And he says, "Oh, protector of the field, Kshetrapala, I was not aware of that you are residing here. So I did not worship you. Please forgive me for this mistake." Iti sahachintayati. He says, and what he did means he put the milk, what he brought the milk, he offered that milk and return back home. So after returning, so next day, Prataha Yavat Agatya. Next day, he came near to the Valmika and he saw a golden coin in that sharava, in that mud pot. He saw the golden coin and he did the same work. He offered the milk every day and he goes to his home and he will come back in the next morning and he will get a gold coin. Like that he was doing every day. So someday what happens means he has to go to another village for some work. So he thought that I should not stop this work. So I will tell my son to give milk or offer milk to the serpent. So he sent his son, please carry milk and offer this milk to. He told his son, offer this milk to the serpent. So as said by father, his son his son carried the milk and he placed it on the cup and he returned back. So the son also thought that, so as advised by father, I have to do like this. He thought and he went back to the home. So next day what happens? Same way. So father has informed me that every day I have to offer the milk to that serpent. So next day, again the Brahmana Putra, Brahmana's son went and he saw the Suvarna Nanya, gold coin, and he took that. He took that gold coin and he thought that maybe there may be or this ant hill must be filled with the gold coins. So what I can do means I will kill that serpent and I can get all the gold coins at once. He thinks like that, and having decided, after thinking like this, next day what he did means, while offering the milk, Tadata Brahmana Putrena Sarpo Lagudena Shirasi Taditaha. While offering the milk, he hit the snake with the stick and by that prahara, what happens? The serpent got hurt, but Daiva Vashat,
somehow by luck the serpent escaped from the death and he Saha Roshat with the angry, what he did means he bite that Brahmana Putra, and after that immediately the Brahmana Putra died. Panchatvam upagataha. So after that what happens? When the Brahmana Putra died, he was burnt by his own people with the wooden nearby the field itself. And next day the Brahmana returned from his work to his own place, and he got to know by his people that his son bite the serpent, and the serpent his son did bad work for the serpent. For the same reason, serpent has bite his son, and he died. He got to know the incident, and he thinks, and he thought that whatever the serpent has done, that was he has given the justice, because he should not, his son should not do that work, but the serpent was done, given the justice. He thought that, but in the same time he felt very sad, because he lost his son because of serpent's justice. But somehow in his mind, or in his manasi, what he thought means, whatever the serpent did, that has given the proper justice for his for son's work, he thinks. So we should not, by this story, the summary of or moral of the story is, we should not hurt anyone. We have to help each other, then only the good fruit we get. If we hurt others or anyone without any reason, then we have to experience, or we have to face the difficulties for our work. So hope this is clear. Okay. तीव्र विषदंशनैः तथा अदशत्. कथं सः दष्टवान् इति अत्र उक्तमस्ति. तीव्र इत्युक्ते घोरैः तस्य विषं, पाय्सनस् इति यद्वदामः, तेन सर्पः तम् अदशत्. ही बैट् हिस् पाय्सनस् टीत् इति एवं भवति. फटा इत्युक्ते फणः, फणी इति अर्थः. फटाटोपैः, फटाटोपभीषणैः इति पदमस्ति. तत्र प्रसारित तावत् बृहदाकारेण तस्य फणिं प्रसार्य स्थितवान् इति अर्थः. तावत् दीनारम् एकं. How to split this one? तावत् दीनारम् एकम् इति पदच्छेदः. अस्तु, प्रत्येकं पदस्यापि किं विभक्ति इत्यादिकम् अपेक्षितम् इति उक्तम्.
तद् अग्रिमकक्षायां पश्यामः। अन्ये प्रश्नाः सन्ति चेत् हस्तम् उत्तोलयन्तु। प्रकाश मोहिनी भगिनी। प्रयोग परिवर्तनं कुरोतु. What does it mean? Just You have flip to question. active, if the sentence is in active voice, you have to change it into passive voice. कर्तरि कर्मणि प्रयोग परिवर्तनम्. Okay. तेन पूजा कृता. Okay. Next, Gopalakrishnan Mahodaya. Bhagini, what is the meaning of prasupto nati dure? Prasupto nati dure. प्रसुप्तः अनतिदूरे. प्रसुप्तः निद्रां कृतवान् इति अर्थः. Nidram. Prasupta means निद्राणवान्. He slept इति अर्थः. धन्यवाद. धन्यवादः. नलिनी भगिनी. Namaste, Bhagini. Namaste. There are long words there. Can you please split and show that so that we'll mark it and keep? Yes, in the next class we'll do that, Bhagini. Dhanyavad. Okay. Gopal Krishnan Mahodaya. Namaste, Bhagini. This help ever, hurt never. Can you please mention in Sanskrit? How do we translate that? Help What ever, Mahodaya? help ever, hurt never. सर्वदा साहाय्यं करोतु, कदापि कदापि क्लेशं मा जनयतु. क्लेशं अथवा मा जनयतु. मा जनयतु. धन्यवादः. धन्यवादः. राजारामन् महोदय. Namaste. Namaste. You will be giving the word meaning, splitting word meaning later on, or Anvaya, like Kavya, you do Anvaya. Here also you will do, or we have to, what we have to do? Word by word meaning you are telling for the full story? Yes, just now I have told no, Mahodaya. If it is needed, we will discuss that in the next class. Next class. Okay. Okay. Dhanyawad. Okay, धन्यवादः. Sandhya Bhagini. न भगिनी मा पीडयतु इति वक्तुं शक्नुमः वा इति मम प्रश्नः. Do not hurt. मा पीडयतु. मा पीडयतु इति शक्यते. तत् वयं सर्वदा उपयुज्यामः खलु. तदर्थं पृच्छति. सम्यक् भवति वा इति. भवति भगिनी. महोदय मा पीडयतु इत्यपि भवति. धन्यवादः भगिनी. धन्यवादः. PS Krishnan Mahodaya. Namo. What is the meaning of Sampradharya and Yedyuhu? Sampradharya, after knowing or Jnatva iti artha. Okay. Having known. Okay. Having known. And Annedyuhu, the word is Annedyuhu, in the next day. Next day. Okay. Thank you, madam. Thank you. Okay. Dhanyavadah. Tarhi, what is the Griha Karyam? What we have to do means, we have to make a list of the Sandhi words from this lesson. You can list out and we'll discuss the grammatical points in the next class. So that is the Griha Karyam for this lesson. And the Shankara Bhagavad Pada exercise questions has been uploaded in the portal under Shankara Bhagavad Padaha part 2. You can see that. So WhatsApp link is available in the course page itself, Bhagini. Please go to the course page once again. Tarhi,
समापयामः। प्रायः अग्रिमे सप्ताहे we will have the test on sandhis. So please prepare and please practice the sandhis, and we will have the test. The details will be shared on Monday. So the test can be taken anytime, but if you practice, you can take, there are multiple attempts are there. The details will be shared in the next Monday. धन्यवादाः. राम राम राम.